श्रीगोपालसहस्रनामस्तोत्रम्। कैलासशिखरे रम्ये गौरीप्रपञ्चशङ्करं ब्रह्माण्डाखिलनाथस्त्वं सृष्टिसंहारकारकः। त्वमेव पूजसे लोके ब्रह्मविष्णुसुरादिभिः नित्यं पठसि देवेश कस्य स्तोत्रं महेश्वर। आश्चर्यमिदमत्यन्तं जायते मम शङ्कर तत्प्राणेश महाप्राज्ञ संशयं छिन्दि मे प्रभो। श्रीमहादेव उवाच धन्यासि कृतपुण्यासि पार्वती प्राणवल्लभे रहस्यातिरहस्यं च यत्पृच्छसि वरानने। स्त्रीस्वभावान् महादेवी पुनस्त्वं परिपृच्छसि गोपनीयं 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 प्रयन्त्रतः। दत्ते च सिद्धिहानिः स्यात्तस्मादत्रेण गोपयेत् इदं रहस्यं परमं पुरुषार्थप्रदायकं। धनरत्नौ गमाणिक्यं तुरङ्गं च गजादिकं ददाति स्मरणादेव महामोक्षप्रदायकं। तत्तेऽहं सम्प्रवक्ष्यामि शृणुष्वावहिता प्रिये। योऽसौ निरञ्जनो देवश्चित्स्वरूपी जनार्दन संसारसागरोत्तरकारणाय नृणां सदा श्रीरङ्गादिकरूपेण त्रैलोक्यं व्याप्य तिष्ठति। ततो लोका महामूढा विष्णुभक्तिविवर्जितः निश्चयं नाधिगच्छन्ति पुनर्नारायणो हरिः। निरञ्जनो निराकारो भक्तानां प्रीतिकामदः बृन्दावनविहाराय गोपालं रूपमुद्वहन्। मुरलीवादनाधारी राधायै प्रीतिमावहन् अंशांशेभ्यः समुन्मील्य पूर्णरूपकलायुतः। श्रीकृष्णचन्द्रो भगवान् नन्दगोपवरोद्यतः धरणीरूपिणी माता यशोदा नन्दगेहिनी। द्वाभ्यां प्राचितो नाथो देवक्यां वासुदेवतः ब्रह्मणाभ्यर्थितो देवो देवैरपि सुरेश्वरः। जातो वन्यां च मुदितो मुरलीवाचनेच्छया श्रिया शार्दं वचः कृत्वा ततो जातो महीतले। संसारसार सर्वस्वं श्यामलं महदुज्ज्वलम् एतज्ज्योतिरहं वन्दं चिन्तयामि सनातनं। गौरतेजो विना यस्तु श्यामतेज समर्चयेत् जपेद्वा ध्यायते वापि स भवेत् पातकी शिवे। स ब्रह्मः सुरापि च स्वर्णस्तेयी च पञ्चमः एतैर्दोषैर्विलप्येत तेजोभेदान्महेश्वरी। तस्माज्ज्योतिरभूद्वेता राधा माधवरूपकं तस्मादिदं महादेवी गोपालेनैव भाषितं। दुर्वाससो मुनेर्मोहे कार्तिक्यां रासमण्डले ततः पृष्टवती राधा सन्देहं भेदमात्मनः। निरञ्जनात् समुत्पन्नं मायातीतं जगन्मयं श्रीकृष्णेन तः प्रोक्तं राधायै नारदाय च। ततो नारद तत्सर्वं विरला वैष्णवास्तथा खलो जानन्ति देवेशि गोपनीयं प्रयन्त्रतः। शटाय कृपणायात डाम्बिकाय सुरेश्वरी ब्रह्महत्यामवाप्नोति तस्मादत्रेण गोपयेत्। ॐ अस्य श्रीगोपालसहस्रनामस्तोत्र महामन्त्रस्य श्रीनारदऋषिः अनुष्टुप्छन्दः श्रीगोपाला देवता कामो बीजं मया शक्तिः चन्द्रकीलकं श्रीकृष्णचन्द्रभक्तिरूपफलप्राप्तये श्रीगोपालसहस्रनामस्तोत्रजपे विनियोगः। ॐ ऐं क्लीं बीजं श्रीं ह्रीं शक्तिः श्रीवृन्दावननिवास कीलकं श्रीराधा प्रियं परं ब्रह्मेति मन्त्रः धर्मादि चतुर्विध पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। न्यासः ॐ नारदऋषये नमः शिरसि अनुष्टुप्छन्दसे नमः मुखे श्रीगोपालदेवतायै नमः हृदये क्लीं कीलकाय नमः नाभौ ॐ ह्रीं शक्त्यै नमः गुहो श्रीं कीलकाय नमः फलायोः ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा। इति मूलमन्त्रः। करन्यासः। ॐ क्लां अङ्गुष्ठाभ्यां नमः। ॐ क्लीं तर्जनीभ्यां नमः। ॐ क्लं मध्यमाभ्यां नमः। ॐ क्लैं अनामिकाभ्यां नमः। ॐ क्लौं कनिष्ठिकाभ्यां नमः। ॐ क्लः करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ क्लां हृदयाय नमः। ॐ क्लीं शिरसे स्वाहा। ॐ क्लं शिखायै वषट्। ॐ क्लैं कवचाय हं। ॐ क्लौं नेत्रत्राय वौषट्। ॐ क्लं अस्त्राय फट्। ॐ मूलमन्त्रन्यासः। क्लीं अङ्गुष्ठाभ्यां नमः। ॐ कृष्णाय तर्जनीभ्यां नमः। गोविन्दाय मध्यमाभ्यां नमः। गोपीजन अनामिकाभ्यां नमः। वल्लभाय कनिष्ठिकाभ्यां नमः। ॐ स्वाहा करतलकरपृष्ठाभ्यां नमः। क्लीं हृदयाय नमः। ॐ कृष्णाय शिरसे स्वाहा। गोविन्दाय शिखायै वषट्। गोपीजनकवचाय हुं। वल्लभाय नेत्रत्रयाय वौषट्। स्वाहा अस्त्राय फट्। ध्यानं। फुल्लेन्दीवरकान्तिमिन्दुवदनं बर्हावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दकलवेणुवादनपरं दिव्याङ्गभूषं भजे। कस्तूरितिलकं ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुं करे कङ्कणं सर्वाङ्गे हरिचन्दनं च कलयन् कण्ठे च मुक्तावलिं गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः। ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालो वेदवेदाङ्गपारगः कृष्णः कमलपत्राक्ष पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुहूभर्ता हर्ता वाराहमूर्तिमान् नारायणो हृषीकेशो गोविन्दो गरुडध्वजः गोकुलेशो महाचन्द्रः शर्वरी प्रियकारकः कमलामुखलोलाक्षः पुण्डरीकः शुभावहः दुर्वासाः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिगोत्रः कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रः गोवर्धनवरप्रदः नन्दादिगोकुलत्रादाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता सर्वकामवरप्रदः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्वारी कामी कामकलानिधिः कलङ्करहितश्छन्दो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलस्वरभूषणः रामो नीलाम्बरो देहि हली द्विविधमर्दनः सहस्राक्षपुरी भेता महामारी विनाशनः शिवः शिवतमो भेता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो धरापतिरुदारधीः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलं ग्रामी धाम ब्रह्म सनातनः रेवतीरमणो राम प्रियञ्चललोचनः रामायणशरीरश्च रामो रमः श्रियः पतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधयिताराधि राधा चित्तप्रमोदकः राधरति सुखोपेतो राधा मोहनतत्परः राधा वशीकरो राधा हृदयाम्बुजो षट्पदः राधालिङ्गनसम्मोदो राधा नर्तनकौतुकः राधा सञ्जातसम्प्रीतो राधा कामफलप्रदः बृन्दापतिः कोकनिधिः कोकशोकविनाशनः चन्द्रापतिश्चन्द्रपतिश्चण्डकोदण्डभञ्जनः रामो दाशरथी रामो भृगुवंश समुद्भवः आत्मरामो जितक्रोधो मोहो मोहन्दभञ्जनः वृषभानुर्भवो भावी काश्यपिः करुणानिधिः कोलाहलो हलो हाली हली हलधरप्रियः राधामुखाब्ज मार्ताण्डो भास्करो रविजो विदुः विधिर्विधाता वरुणो वारुणो वरुणीप्रियः रोहिणी हृदयानन्दी वसुदेवात्मजो बलिः नीलाम्बरो रौहिणेयो जरासन्धवधोमलः नागो जवाम्बो विरुदो वीरः वरदो बलि गोपदो विजयी विद्वान् शिपिविष्टः सनातनः परशुराम वचोग्राही वरग्राही शृगालः। दमघोषोपदेष्टा च रतग्रही सुदर्शनः वीरपत्री यशस्राता जराव्याधिविदाकतः द्वारका वासतत्त्वज्ञो कृताशनवरप्रदः यमुनावेगसंहारी नीलाम्बरधरः प्रभुः विभुः शरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वशं विनाशकः वामनो वामनीभूतो वमनो वमनारुहः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलूखली महामानो दामबद्धाह्महीशमी भक्तानुकारी भगवान् केशवोचलधारकः केशिः मधुहा मोही वृषासुरविघाकतः अगासुरविघाती च पूतनामोक्षदायकः कुब्जा विनोदिनी भगवान् कंसमृत्युर्महामुखी अश्वमेधो वाजपेयो गोमेधो नरमेधवान् कन्दर्पकोटिलावण्यश्चन्द्रकोटिसुशीतलः रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाञ्छितप्रदः कमली कमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्यादिकचितश्च महामायी मदोत्कटः ताटकारिः सुरस्त्राता मारीच क्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः कूरदूषणसंहारी साकेतपुरवासवान् चन्द्रावलिपतिः कूलः केशी कंसवधो मरः माधवो मधुहा माध्वी माध्वीको माधवी विभुः मुञ्जाटविगाहमानो धेनुकारिर्दशात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा तालवनो देशी भाण्डीरवनशङ्करः तृणावर्तकृपाकारी वृषभानुसुतापतिः राधाप्राणसमो राधावदनाब्ज मधुत्कटः गोपीरञ्जनदैवज्ञः लीलाकमलपूजितः क्रीडाकमलसन्देहो गोपिका प्रतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहः कामः कामारि भक्तश्च पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्षो क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभोदरी ब्रह्मः कुन्तली कुन्ती सुतरक्षी महामनाः यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडवदोद्दामो गोपीरक्षणतत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः फल्गुणः फल्गुणसखो विराधवदकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अङ्कुशो भूसुरो भावो भामको भ्रामको हरिः सरलः शाश्वतो वीरो यदुवंशास्व्यात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमालाविभूषणः तुलसीदामशोभाढ्यो जलान्तरविनाशनः सूरः सूर्यो मुकुन्दश्च भास्वरो विश्वपूजितः रविस्तमोहा वह्निश्च बाडबो बडबालः दैत्यदर्पविनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो बृन्दावनाथो वरोदकः प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोमतिः गङ्गा च यमुनारूपो गोदा वेत्रवती तथा कावेरी नर्मदा तापी गण्डकी सरयूरजः राजसस्ताम सरस्वती सर्वाङ्गी सर्वलोचनः सुधामयो मृतमयो योगिनां वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णु शचीपतिः वंशी वंशधरो लोको विलोको मोहनाशनः रवरावो रवो रावो बलो बलो वालो वलाहकः शिवो रुद्रो नलो नीलो लाङ्गली लाङ्गलाश्रयः पारदः पावनो हंसो हंसारूढो जगत्पतिः मोहिनी मोहनो मायी महामायो महासुखी वृषो वृषा कपिकालः कालीदमनकारकः कुब्जा भाग्यप्रदो वीरो राजकक्षयकारकः कोमलो। वारुणी राजा जलजो जलधारकः हारकः सर्वप्रापज्ञः परमेष्टि पितामहः खड्गधारी कृपाकारी राधारमणसुन्दरः द्वादशारण्यसम्भोगी शेषनागफनालयः कामः श्यामः सुखश्रीधः श्रीपतिः श्रीनिधिः कृतिः हरिर्हरो नरो नारो नरोत्तम इषुप्रियः गोपालचित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरी गुरुरणाश्रयः साधुर्मधुर्विदुर्दाता त्राता क्रूरपरायणः रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वने वनाध्यक्षो महावन्दो महामुनिः स्यमन्तकमणिप्राज्ञः विघ्नो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वार्धन्यो वर्धनो वर्धी वर्धिनस्तु सुखप्रियः वर्धितो वर्धको वृद्धो वृन्दारकजनप्रियः गोपालरमणी भर्ता साम्बुकुष्ठविनाशनः रुक्मिणी हरणप्रेमा प्रेमी चन्द्रावलीपतिः श्रीकर्ता विश्वभर्ता च नारायण नरो बलि गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकदारकः स्वश्रेषं शिवं भद्रं भावुकं भुवकं शुभं शुभात्मकः शुभः शास्ता प्रशस्तो मेघनादः ब्रह्मण्यदेवी दीनानामुद्वारकरणक्षमः कृष्णः कमलपत्राक्षः कृष्णकमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किलि मीली हिली गिली गोली गोलो गोलालयो गुली गुग्गुली मारकी शाकी वटः पिप्पलकः कृति मेचः कालहर्ता च यशोदा यश एव च अच्युतः केशवो विष्णु हरि सत्यो जनार्दनः हंसो नारायणो नीलो लीनो भक्तिपरायणः जानकी वल्लभो रामो विरामो विषनाशनः सिंहभानुर्महाभानुर्वीरभानुर्महोदधिः समुद्रो विरकपूरः पारावारः सरित्पतिः गोकुलनन्दकारी च प्रतिज्ञापरिपालकः सदा रामः कृपारामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः कमलाश्वतरो रामो रामायणप्रवर्तकः दोर्ध्रुवो दिवसो दिव्यो भव्यो भागी पयापहः पावर्ती भाग्यसहितो भर्ता लक्ष्मी सहायवान् विलासी साहसी सर्वी गर्वी गर्वितलोचनः सुरारिलोकधर्मज्ञो जीवनो जीवनात्मकः यमो यमारिर्यमनो यमी याम विघातकः वंशुली पांशुली पांशु पाण्डुरर्जुन वल्लभाः ललिता चन्द्रिकामाला माले मालाम्बु शाश्रयः अम्बुजाक्षो महायाक्षो दक्ष चिन्तामणिप्रभुः मणिर्दीनमणिश्चैव केदारो बदरीश्रयः बदरीवनसम्प्रीतो व्यासः सत्यवतीसुतः अमरारिणिहन्ता च सुधा सिन्धु विदूदयः चन्द्रो रविः शिवः शूली चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीधः श्रीदेवो देवकीसुतः श्रीपतिः पुण्डरीकाक्षः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः नारायणः परं धाम देवदेवो महेश्वर चक्रपाणिः कलापूर्णो वेदवेद्यो दयानिधिः भगवान् सर्वभूतेशो गोपालः सर्वपालकः अनन्तो निर्गुणो नित्यो निर्विकल्पो निरञ्जनः निराधारो निराकारो निराम्बासो निराश्रयः पुरुषः प्राणवातीतो मुकुन्दः परमेश्वरः क्षणावणिः सर्वभौमो वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो माधवो मधुरापतिः देवकी गर्भसम्भूतो यशोदा वत्सलो हरिः शिवः सङ्कर्षणः शम्भुर्भूतनाथो दिवस्पतिः अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीमूतसन्निभः कलाक्षयश्च सर्वज्ञः कमलारूपतत्परः ह्यषिकेशो केशः पीतवास वासुदेवप्रियात्मजः नन्दगोपकुमारार्यो नवनीत ताशनो विभुः पुराणः पुरुषश्रेष्ठ शङ्खपाणिः सुविक्रमः अनिरुद्धश्चक्रधरः शार्गपाणिश्चतुर्भुजः गदाधरः सुरातिघ्नो गोविन्दो नन्दकायुधः बृन्दावनचरः शौरिर्वेणुवाद्यविशारदः तृणावर्तान्तको भीमसाहसो बहुविक्रमः शकटासुरसंहारी बकासुरविनाशनः धेनुकासुरसंहारी। धेनुकासुरसंहारी पूतनारिर्नृकेसरी पितामहो गुरुसाक्षी प्रत्यगात्मा सदाशिवः अप्रमेयः प्रभुः प्राज्ञो प्रतर्क्य स्वप्रवर्तनः धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवसंस्तुतः क्षीरादिशयनो दाता लक्ष्मीवान् लक्ष्मणग्रजः धात्री पतिरमेयात्मा चन्द्रशेखरपूजितः लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कोटिमन्मथसौन्दर्यो जगन्मोहनविग्रहः मन्दस्मिततनुर्गोपगोपिकापरिवेष्टितः फुलारविन्दनयनश्चानूरान्द्रिनिषूदनः इन्दीवरदलश्यामो बर्हावतंसकः मुरलीनिनदाह्लादो दिव्यमालाम्बरावृतः सुकपोलयुगः सुभ्रूयगुलः सुललाटकं कम्बुग्रीवो विशालाक्षो लक्ष्मीवाञ्छुलभक्षणः पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितशुद्धो दुष्टशत्रुनिर्बणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणपेतुः कटिसूत्रविराजितः मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिका नयनानन्दः पूर्णचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधा मन्मथवैभवः गोपनारी प्रियो दान्तो गोपी वस्त्रापहारकः शृङ्गारमूर्ति श्रीधामा तारको मूलकारणं सृष्टिसंरक्षणोपाय क्रूरासुरविभञ्जनः नरकासुरसंहारी मुरारिर्वैरिमर्दनः आदितेया प्रियो दैत्यभीकरो यदुशेखरः जरासन्धकुलध्वंसी कंसारातिसुविक्रमः पुण्यश्लोककीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणी रमणः सत्यभामा जाम्बवती प्रियः मित्रविन्दानग्रजिति लक्ष्मणा समुपासितः सुधाकरकुले जातोऽनन्तः प्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारका षट्टनस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशश्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वैद्यो ब्रह्माण्डनायकः गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः षट् गुणैश्चर्यसम्पन्नः पूर्णकामो धरन्धरः महानुभावः कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहारकारणं सर्वकारणं गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसन्धः सत्यवाक् सत्यविक्रमः सत्यव्रतः सत्यरथः सत्यधर्मपरायणः आपन्नार्तिप्रशमनः द्रौपदी मानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तिवश्यो गुणातीतः सर्वैश्चर्यप्रदायकः दमघोषश्रुतद्वेषी बाणबाहुर्विखण्डनः भीष्म भक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थस्यन्दनसारथिः नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरज्ञो वामनो बलिबन्धनः गजेन्द्रवरदः स्वामी सर्वदेवनमस्कृतः शेषपर्यङ्कशयनो वैनतेयरथो जयी अव्याह्यतबलैश्चर्यसम्पन्नः पूर्णमानकः योगीश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगिह्यत्पङ्कजावासो योगमायासन्वितः नादबिन्दुकलातीतश्चतुर्वगफलप्रदः सुषुम्नामार्गसञ्चारी देहस्यान्तरसंस्थितः देहेन्द्रियमनः प्राणसाक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देहि ज्ञानदर्पणगोचरः। तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मण्यः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राच सहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तसर्वभावज्ञो गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्री नित्यमङ्गलम् व्यूहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दधनीभूतो गोपवेषधरो हरिः कलापकुसुमाश्यसकोमलः शान्तविग्रहः गोपाङ्गनावृतान्तो वृन्दावनसमाश्रयः वेणुनादरतः श्रेष्ठो देवानां हितकारकः जलक्रीडासमासक्तो नवनीतस्य तस्करः गोपालकामिनी जारश्चोर जारशिखमणिः परज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्रशेखरो देवशेखरः विज्ञानज्ञानसन्धानस्तेजोराशिर्जगत्पतिः भक्तालोकप्रसन्नात्मा भक्तमन्दारविग्रहः भक्तदारिद्र्यशमनो भक्तानां प्रीतिदायकः भक्तादीनमनाः पूज्यो भक्तलोकशिवङ्करः भक्ताभीष्टप्रदः सर्वभक्ता गौगणिकृन्तकः अपारकरुणा सिन्धुर्भगवान् भक्ततत्परः इति श्रीराधिकानाथ नम्रां सहस्रमीरितां स्मरणात् पापराशीनां खण्डनं मृत्युनाशनं वैष्णवानां प्रियकरं महादारिद्र्यनाशनं ब्रह्महत्यासुपानं परश्रीगमनं तथा परद्रव्यापहरणं परद्वेषसमन्वितं मानसं वाचिकं कायं यत्पापं पापसम्भवं सहस्रनाम पठनात् सर्वे नश्यन्ति तत्क्षणात् महादारिद्र्ययुक्तो वै वैष्णवो विष्णुभक्तिमान् कार्तिक्यां यः पठेत् रात्रौ शतमष्टोत्तरं क्रमात् पीताम्बरधरो धीमान् मृगन्धि पुष्पचन्दनैः पुस्तकं पूजयित्वा च नैवेद्याभिरेव च राधाध्यानाङ्कितो धीरो वनमाला विभूषितः शतमष्टोत्तरं देवी पठेन्नाम सहस्रकं चैत्रे कृष्णे च शुक्ले च सङ्क्रान्तिवासरे पठितव्यं प्रयत्नेन त्रैलोक्यं मोहयेत् क्षणात् तुलसी मालया युक्तो वैष्णवो भक्तितत्परः रविवारे च शुक्रे च द्वादश्यां श्राद्धवासरे ब्राह्मणं पूजयित्वा च भोजयित्वा विधानतः पठेन्नाम सहस्रं च ततः सिद्धिः प्रजायते महानिशायां सततं वैष्णवो यः पठेत् सदा देशान्तरगता लक्ष्मी समायाति न संशयः त्रैलोक्योनि महादेवी सुन्दर्यः काममोहिता मुग्धाः स्वयं समायान्ति वैष्णवं च भजन्ति ताः रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् गर्भिणी जनयेत् पुत्रा कन्यां विदन्ति सम्पत्तिं राजानो वशतां यान्ति किं पुनः शूद्रमानुषाः सहस्रनाम श्रवणात् पठनात् पूजनात् प्रिये धारणात् सर्वम् आप्नोति वैष्णवो नात्र संशयः वंशीवटे चान्यवटे तथा पिप्पलखेतवा कदम्बपादपतले श्रीगोपालस्य सन्निधौ यः पठेद्वैष्णवो नित्यं स याति हरिमन्दिरं कृष्णोक्तं राधिकायै तया प्रोक्तं पुरा शिवे नारदाय मया प्रोक्तं नारदेन प्रकाशितं मया तव वरारोहे प्रोक्तमेतत् सुदुर्लभं गोपनीयं प्रयत्नेन न प्रकाश्यं कदाचन शठाय पापिने चैव लम्पटाय विशेषतः न दातव्यं न दातव्यं न दातव्यं कदाचन देयं शान्ताय शिष्टाय शिष्याय विष्णुभक्तिरताय च गोदान ब्रह्मयज्ञा देवार्जपेयशतस्य च अश्वमेधसहस्रस्य फलं पाठे भवेद्ध्रुवं मोहनं स्तम्भनं चैव मारणोच्चाटनादिकं यद्दच्छन्ति चित्तेन तत्प्राप्नोति वैष्णवः। एकादश्यां नरः स्नात्वा सुगन्धद्रव्यतैलकः आहारं ब्राह्मणे दत्त्वा दक्षिणं स्वर्णभूषणम् ततः प्रारम्भकर्तासौ सर्वं प्राप्नोति मानवः। शतावृतसहस्रं च यः पठेद्वैष्णवो जनः श्रीबृन्दावनचन्द्रस्य प्रसादात् सर्वमाप्नुयात्। यद्गृहे पुस्तकं देवी पूजितं चैव तिष्ठति न मारीच दुर्भिक्षं नोपसर्गभयं क्वचित्। सर्पादिभूतयक्षाद्या नश्यन्ते नात्र संशयः। श्रीगोपालो महादेवी वसेत् तस्य गृहे सदा यद्गृहे च सहस्रं च नाम्नां तिष्ठति पूजितम्। इति श्री सम्मोहनतन्त्रे हरगौरीसंवादे श्रीगोपालसहस्रनामस्तोत्रम्।